श्रीगुरुभ्यो नमः हरिः ओम् तच्छं यो रावृणीमहे गातुं यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् भेषजम् श्यं नो अस्त्वद्विपदे शम् चतुष्पदे श्या तिश्याः सहस्रशीरुषा पुरुषः स सभूमिम् विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतम् यच्च भव्यम् पुरामृतत्वस्येशानः यदन्नेनाधिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वबुधैत्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वम् व्यक्रामतो साशनालशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदार्यम् ग्रीष्म यज्ञः शरद्धविः सप्तास्यासम्मरुधिनयः त्रिः सप्त समिधः कृताः देवा यद्यज्ञम् तन्मानाः अपध्रन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि पुरुषम् जातमग्रतः तेन देवा अयजन्ता साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् पृषदाज्ञम् पशुगुस्तागुश्चक्रे वायव्यान् आरण्याङ्ग्राम्याश्च तस्माद्य ये तस्माद्यज्ञात् सर्वभूतः अर्जः सामालिजज्ञिरे चन्दागुंसि जज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चो भयादः गावो ह तस्मात् तस्मात् जाता अजा वयः यत्पुरुषम् व्यदधुः कतिरा व्यकल्पयन् मुखम् किमस्य को बाहु कावोरूपादाच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरू तदस्य यद्वैष्यः पद्भ्यागुम् शूत्रोऽजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ द्यौः समवर्तत

ेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हराकम् महिमानः यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः तस्य त्वष्टा विदधत्रूपमेति तत्पुरुषस्य विश्वमायानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवन्दम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरैचीनाम् पदमिच्छन्ति मेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो, पुरो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यशस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीश्यते दे लक्ष्मी च पत्न्यो अहो रात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौव्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण तच्छं योरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् विगातु भेषजम् शं नो अस्तु द्विपदे शं चतुष्पदे शान्तिः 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 Be by user.

মিঠাত কাঁটা দাঁত খালি চুল সাদাটা ঢাকা শোনা